ॐ श्री गणेशाय नमः। अथ श्री नारायण कवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्या बुभुजे श्रियां भगवस्तन्ममाख्याहि वर्मनारायणात्मकां यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्योद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदयम् ओंकारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये अणकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतां विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् ध्यायाननो मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवता जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात्। बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्रहर्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवो पराण्डे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा रात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्याद् अनुसन्ध्यं प्रभाते विश्वेशरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धि दन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुताशः। गदे सनिस्पर्शनविस्फुलिङ्गे निष्पिढ्य निष्पिढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथप्रेतमातृ पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् सतचन्द्रछादयत् विषामघोनां हर पापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च। सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृत्स्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। भगवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यञ्जसायेन दंसितो सुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः। सवाल्खिल्यवचनात् अस्थीन्यादाय विस्मितः। प्राप्यां प्राच्यां सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्याम् अधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्या बुभुजे श्रियां। भगवस्तन्ममाख्याहि वर्मनारायणात्मकां यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्योद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदयम् ओंकारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये अणकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतां विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् ध्यायाननो मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवता जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्रहर्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा रात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यात् अनुसन्ध्यं प्रभाते विश्वेशरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धि दन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुताशः गदे निस्पर्शन विस्फुलिङ्गे निष्पिढ्य निष्पिढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमातृ पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् सतचन्द्रछादयत् विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृत्स्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। भगवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यञ्जसायेन दंसितो सुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवाल्खिल्यवचनात् अस्थीन्यादाय विस्मितः। प्राप्यां प्राच्यां सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्याम् अधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्या बुभुजे श्रियां। भगवस्तन्ममाख्याहि वर्मनारायणात्मकां यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्योद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदयम् ओंकारं विकारमनुमूर्धनि। षकारं तु भ्रुवोर्मध्ये अणकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतां विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात्प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात्। सनत्कुमारो वतु कामदेवात् ध्यायाननो मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवता जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्रहर्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा रात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यात् अनुसन्ध्यं प्रभाते विश्वेशरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं। दन्दग्धि दन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुताशः। गदे सनिस्पर्शनविस्फुलिङ्गे निष्पिढ्य निष्पिढ्य जितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथ प्रेतमातृ पिशाच विप्रग्रहघोरदृष्टीन्। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि। चक्षुंसि चर्मन् सतचन्द्रछादयत् विषामघोनां हरपापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च। सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोमश्छन्दोमयः प्रभुः। रक्षत्वशेषकृत्स्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः। बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः। प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। भगवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यञ्जसायेन दंशितो सुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः। योगधारणया स्वाङ्गं जहौ स मरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवाल्खिल्यवचनात् अस्थीन्यादाय विस्मितः। प्राप्यां प्राच्यां सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः। तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्याम् अधिगतो विश्वरूपाच्छतक्रतुः। त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्या बुभुजे श्रियां। भगवस्तन्ममाख्याहि वर्मनारायणात्मकां। यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्यं वरमाह तदिहैकमनः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः। कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्योद्भय आगते। दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुर्वो उदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात्। द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदयम् ओंकारं विकारमनुमूर्धनि। शकारं तु भ्रुवोर्मध्ये अणकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतां विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशान् दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः। पायान्नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः। रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात्। सनत्कुमारो वतु कामदेवात् ध्यायाननो मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवता जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्रहर्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा रात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यात् अनुसन्ध्यं प्रभाते विश्वेशरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं। दन्दग्धि दन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुताशः। गदे सनिस्पर्शनविस्फुलिङ्गे निष्पिढ्य निष्पिढ्य जितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथप्रेतमातृ पिशाच विप्रग्रहघोरदृष्टीन्। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि। चक्षुंसि चर्मन् सतचन्द्रछादयत् विषामघोनां हरपापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च। सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोमश्छन्दोमयः प्रभुः। रक्षत्वशेषकृत्स्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः। बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः। पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। भगवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यञ्जसायेन दंसितो सुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवाल्खिल्यवचनात् अस्थीन्यादाय विस्मितः। प्राप्यां प्राच्यां सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्याम् अधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्या बुभुजे श्रियां। भगवस्तन्ममाख्याहि वर्म नारायणात्मकां यथा तथा इनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्योद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुर्वो उदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्याद ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदयम् ओंकारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये अणकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतां विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे। दरारिचर्मासि गदेषु चाप पाशान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् ध्यायाननो मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवता जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाषण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्रहर्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा रात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यात् अनुसन्ध्यं प्रभाते विश्वेशरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धि दन्दग्ध्यरिसैन्यमासु कक्षं यथा वातसखो हुताशः गदे सनिस्पर्शनविस्फुलिङ्गे निष्पिढ्य निष्पिढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमातृ पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मन् सतचन्द्रछादयत् विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोमश्छन्दोमयः प्रभुः रक्षत्वशेषकृत्सेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। भगवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यञ्जसायेन दंशितो सुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात्स विमुच्यते। न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवाल्खिल्यवचनात् अस्थीन्यादाय विस्मितः। प्राप्यां प्राच्यां सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्याम् अधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणार्पणमस्तु।